श्रीसूर्यनारायणन् दिव्यकवचस्तोत्रमहामन्त्रस्य हिरण्यगर्भऋषिः अनुष्टुप्छन्दः श्रीसूर्यनारायणो देवता सोमबीजं ह्रां शक्ति यां कीलकम् श्रीसूर्यनारायण प्रसाद सिद्धर् जपे विनियोगः त्रिमूर्तिरूपं विश्वेशं शूलमुद्गरधारिणं हिरण्यवर्णं सुमुखं छायायुक्तं रविं भजे भास्करो मे शिरः पातु ललाटं लोकबान्धव कपोलोत्रयीमय पातु नासिकां विश्वरूपभद्र नेत्रे चाधोक्षज पातु कण्ठं सप्ताश्ववाहनः मार्ताण्डो मे भुजौ पातु कक्षौ पातु दिवाकरः पातु मे हृदयं पूषा पक्ष पातु तमोहर कुक्षिं मे पातु मिहिरो नाभिं वेदान्तगोचर द्युमणिर्मे कटिं पातु गुह्यं मे अब्जबान्धवः पातु मे जानुनी सूर्यो ऊरुपात्वुर्विक्रमः चित्रभानुः सदा पातु जानुनी पद्मिनी प्रियः जङ्घे पातु सहस्रांशो पादौ सर्वसुरार्चितः सर्वाङ्गं पातु लोकेशो बुद्धिसिद्धिर्गुणप्रदः सहस्रभानुर्मे विद्यां पातु तेज प्रभाकर अहोरात्रो सदा पातु कर्म साक्षी परन्तपः आदित्यकवचं पुण्यं यः पठेत् सतं शुचिः सर्वरोगविनिर्मुक्तो सर्वोपद्रववर्जितः तापत्रयविहीनः सन् सर्वसिद्धिम् अवाप्नुयातु संवत्सरेण कालेन सुवर्णतन्नुतां व्रजेत् क्षयापस्मारकुष्ठादि गुल्मव्याधिविवर्जितः सूर्यप्रसाद सिद्धात्मा सर्वाभीष्टफलं लभेत् आदित्यवासरे स्नात्वा कृत्वा पायसमुत्तमम् अर्कपत्रे तु निक्षिप्य दानं कुर्याद्विचक्षण एकभुक्तं व्रतं सम्यक् संवत्सरमथाचरे पुत्रपौत्रान् लभे लोके चिरञ्जीवी भविष्यति स्वद्भुवर्भूरोमिति दिग्विमोकः इति श्रीहिरण्यगर्भसंहितायां श्रीसूर्यनारायण दिव्यकवचस्तोत्रं सम्पूर्णम्